हरिः ओम्। श्री असितकृतं शिवस्तोत्रम्। श्री असित उवाच जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः गुरूणां गुरवे नमः गुरूणां गुरवे नमः। मृत्योरमृत्योस्वरूपेण मृत्यो संसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तुते मृत्युञ्जय नमोऽस्तुते। कालरूपं कलयतां कालकालेशकारणा कालादतीतकालस्य कालकाला नमोऽस्तुते कालकाल नमोऽस्तुते। गुणातीता गुणाधार गुणबीज गुणात्मकः गुणेश गुणिनां बीज गुणिनां गुरवे नमः गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्म भावन तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तुते ब्रह्मबीज नमोऽस्तुते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत शास्त्रनेत्रश्च पुलकाञ्चितविग्रहः पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठे वर्षमेकं हविष्यासि शङ्करस्य महात्मनः शङ्करस्य महात्मनः। स लभेद वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिं यात्यन्ते शिवसन्निधिम्। अथ श्री सप्तकामः श्री ब्रह्मवैवर्ता पुराणे असितकृतं श्री शिवस्तोत्रम्।